अथ श्रीमद्भागवतमहापुराणं स्कन्दं 2 अध्यायं 5 श्लोकास् 21 to 42। कालं कर्म स्वभावं च मायेशो मायया स्वया आत्मन् यदृच्छया प्राप्तं विबुभूषुरुपाददे। कालात् गुणव्यतिकरः परिणामस्वभावतः कर्मणो जन्म महतः पुरुषाधिष्ठिताद् अभूत्। महतस्तु विकुर्वाणात् रजसत्त्वोपबृंहितात् तमः प्रधानस्तु अभवत् द्रव्यज्ञानक्रियात्मकः। तमः प्रधानस्त्वभवत् द्रव्यज्ञानक्रियात्मकः। सोऽहङ्कार इति प्रोक्तो विकुर्वन् समभूत्त्रिधा वैकारिकस्तैजसश्च तामसश्चेति यद्भिधा। द्रव्यशक्तिः क्रियाशक्तिः ज्ञानशक्तिरिति प्रभो। तामसादपि भूतादेः विकुर्वाणाद् अभून्नभः तस्य मात्रा गुणशब्दो लिङ्गं यद्द्रष्टु दृश्ययोः। नभसोऽथ विकुर्वाणात् अभूत् स्पर्शगुणो अनिलः परान्वयात् शब्दवांश्च प्राणवोजस्सहो बलम्। वायोरपि विकुर्वाणात् कालकर्म स्वभावतः उदपद्यत तेजो वै रूपवत् स्पर्शशब्दवत्। तेजसस्तु विकुर्वाणात् आसीदम्बोरसात्मकम् रूपवत् स्पर्शवच्छाम्बो घोषवच्छ परान्वयात्। विशेषस्तु विकुर्वाणात् अम्भसो गन्धवानभूत् परान्वयात् रसस्पर्श शब्दरूपगुणान्वितः। वैकारिकान् मनोजज्ञे देवा वैकारिकादश दिग्वातार्कप्रचेतोष्वी वह्नीन्द्रोपेन्द्रमित्रकाः। तैजसात्तु विकुर्वाणात् इन्द्रियाणि दशाभवन् ज्ञानशक्तिः क्रियाशक्तिः बुद्धिः प्राणश्च तैजसौ। श्रोत्रं त्वक् घ्राणदृग्जिह्वा वाग्दोर्मेढ्राङ्घ्रिपायवः। यदैते असङ्गता भावा भूतेन्द्रियमनोगुणाः। यदा यतननिर्माणे न शेकुर्ब्रह्मवित्तमा तदा संहत्य चान्योन्यं भगवच्छक्तिचोदिताः सदसत्त्वम् उपादाय चोभयं ससृजुर्ह्यदः। वर्षपूगसहस्रान्ते तद् अण्डम् उदकेशयम् कालकर्म स्वभावस्थो जीवो अजीवम् अजीवयत्। स एव पुरुषस्तस्मात् अण्डं निर्भिद्य निर्गतः सहस्रोर्वङ्घ्रिबाह्वक्षः सहस्राननशीर्षवान्। यस्येह अवयवैर्लोकान् कल्पयन्ति मनीषिणः कट्यादिभिरधः सप्त सप्तोर्ध्वं जघनादिभिः। पुरुषस्य मुखं ब्रह्मा क्षत्रमेतस्य बाहवः ऊर्वोर्वैश्यो भगवतः पद्भ्यां शूद्रोऽभ्यजायत। भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः
हृदा स्वर्लोक उरसा महर्लोको महात्मनः ग्रीवायां जनलोकश्च तपोलोकस्तनद्वयात् मूर्धभिः सत्यलोकस्तु ब्रह्मलोकः सनातनः तत्कट्यां चातलं क्लुप्तं तत्कट्यां च अतलं क्लुप्तम् ऊरुभ्यां वितलं विभोः जानुभ्यां सुतलं शुद्धं जङ्घाभ्यां तु तलातलम् महातलं तु गुल्फाभ्यां प्रपदाभ्यां रसातलं पातालं पादतलता इति लोकमयः पुमान् भूर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः स्वर्लोकः कल्पितो मूर्ध्ना इति वा लोककल्पना इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पञ्चमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।